श्री गणाधिप नमः। ॐ सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं वान् प्रजावान् पशुवान् भवति। ये एवं वेद योपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। योऽग्निरायतनं वेद आयतनवान् भवति। आपो वा अग्निरायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति। यो वायुरायतनं वेद आयतनवान् भवति। आपो वै वारायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। असो वै तपन्नामायतनम् आयतनवान् भवति। यो मुष्य तपत आयतनं वेद आयतनवान् भवति। आपो वा आमुष्य तपत आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति। यच्चन्द्रमस आयतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राण वा अपामायतनम् आयतनवान् भवति। यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वै नक्षत्रमायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। पर्जन्यो अपामायतनम् आयतनवान् भवति। यस्पर्जन्यस्सायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्सायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति। यः संवत्सरस्सायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्सायतनम् आयतनवान् भवति। य एवं वेद यो पुष्यमावं प्रतिष्ठिताम् प्रत्येव तिष्ठति। ॐ सर्वेश्वराय विद्महे मन्त्ररूपाय धीमहि तन्नो वेदः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। सर्वं श्रीकृष्णार्पणमस्तु।